वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभम् निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारती तीर्थविद्यारण्यमुनीश्वरौ नत्वा श्री भारती तीर्थ विद्यारण्यमुनीश्वर अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पंचदशीं कैवल्यपदसिद्धये श्री विद्यारण्य मुनिकृत पंचदशी नाम ग्रंथस्य द्वैत विवेक प्रकरणस्य सारः अस्माभिः दृश्यते। दृष्टवन्तः वयं गतवर्गे प्रथमश्लोकः द्वैत विवेक प्रकरणस्य परिचयं कारयित्वा द्वितीयश्लोकतः आरभ्य त्रयोदश श्लोकपर्यन्तम् ईश्वरसृष्ट द्वैतं विस्तारेण उक्तः द्वैत विषये चर्चा क्रियते। चर्चा अभवत्।
सृष्टेः पूर्वं सत् एव आसीत्। इदं जगत् सृष्टेः पूर्वं सृष्टेः प्राक् सूक्ष्मरूपेण अव्यक्तरूपेण वर्तते। सृष्टेः पश्चात् सतः एव ब्रह्मणः एव ईश्वरात् एव इदं जगत् अभवत्। एतत् जगत् अतः ईश्वरेण सृष्टमिति इति उच्यते। ईश्वरात् ब्रह्मणः आयाति, अतः ईश्वर सृष्टम् इदं जगत् ईश्वर सृष्टं द्वैतं। तत्रापि जीवसृष्टद्वैतमपि अस्ति। अतः ईश्वर सृष्टद्वैतम् ईश्वर सृष्टद्वैतं जीव सृष्टद्वैतम् इति द्विधा भवति। द्वैतस्य विभजनम् आचार्येण क्रियते। ईश्वर सृष्टद्वैतं जीव सृष्टद्वैतम्। अत्र त्रयोदश श्लोकतः आरभ्य क्षम्यताम्, चतुर्दश श्लोकतः आरभ्य सप्तान ब्राह्मणे द्वैतम् इति अस्मात् श्लोकतः आरभ्य 31 श्लोकपर्यन्तं जीवश्रेष्ठद्वैतविषये चर्चा अभवत्। अतः ईश्वरसृष्टद्वैतं 13 श्लोकपर्यन्तं, जीवसृष्टद्वैतं 31 श्लोकपर्यन्तं द्वैतं कथम् अभवत्, कः हेतुः इति सर्वम् अत्र उच्यते। उक्त्वा अत्र प्रश्नः भवति, द्वैतद्वयोः ईश्वरसृष्टद्वैतम् ईश्वरसृष्टद्वैतम् इति द्वैतद्वयमस्ति। तयोः ईश्वरसृष्ट जीवसृष्टद्वैतयोः कः बन्धकारणम् इति प्रश्नः। कः बन्धकारणं भवति, कः बन्धहेतुः इति निश्चयरूपेण वक्तुं शक्यते। तदर्थम् आचार्येण अत्र चर्चा क्रियते। 32 श्लोकतः आरभ्य 37 श्लोकपर्यन्तं जीवसृष्टद्वैतम् एव बन्धकारणम् इति निश्चितरूपेण प्रक्रियायां साहाय्येन आचार्यः सम्यक् स्पष्टतया आचार्यः उक्तवान्। यद्यपि द्वैतद्वयम् अस्ति, तथापि ईश्वरसृष्टद्वैतं कदापि बन्धकारणं न भवति, जीवानां बन्धकारणं न भवति। जीवसृष्टद्वैतम् एव बन्धकारणं भवति। कथम्? अन्वय व्यतिरेक प्रक्रियया आचार्येण स्पष्टतया अत्र उक्तमस्ति। मनोमय प्रपञ्चः एव, मनोमय विषयः एव, द्वैत प्रपञ्चः एव बन्धकारणम् इति अन्वयव्यतिरेकाभ्यां निश्चितरूपेण निश्चीयते आचार्येण। यदि मनोमय प्रपञ्चः अस्ति तर्हि संसारः अस्ति। मनोमय प्रपञ्चः नास्ति
संसारः नास्ति। मनोमय प्रपञ्चस्य सत्त्वे संसारस्य सत्त्वम्, मनोमय प्रपञ्चस्य अभावे संसारस्य अभावः इति उदाहरणद्वयेन आचार्येण निश्चितरूपेण उक्तमस्ति। जीवसृष्टद्वैतमेव संसार हेतुः इति। अत्र 37 श्लोके 37तमश्लोके पूर्वं 36तमश्लोके एकः आक्षेपः क्रियते पूर्वपक्षिणा विज्ञानवादिना। तेन किम् उच्यते? यदि मनोमय प्रपञ्चः बन्धकारणं भवति, मनोमय प्रपञ्चम् एव बन्धकारणमिति यदि वयम् अङ्गीकुर्मः, तर्हि सिद्धान्तस्य हानिः भवति। सिद्धान्तस्य हानिः भवति इति बौद्धमतस्य विज्ञानवादिनः वदन्ति। विज्ञानवादी न वदन्ति इदं जगत् मानसमेव न तु वास्तविकतया अस्ति, भाग्यविषयः नास्ति एव इति तेन उच्यते। भाग्यविषयः नास्ति इति अस्माकं मतं। भवान् अपि वदति भाग्यविषयः बन्धकारणं नास्ति इति। अतः द्वयोः मतं समम् एव, समानम् एव इति विज्ञानवादिना आक्षेपः क्रियते। तस्य उत्तरं वयं वदामः। मनोमय प्रपञ्चः तु भाग्यविषयानुसारं भवति, किन्तु भाग्यविषयः न व्यर्थः। भाग्यविषयः नास्ति इति वयं न वदामः। मनोमयस्य कारणं, मनोमयप्रपञ्चस्य कारणं, मनोमयप्रपञ्चस्य कारणं भाग्यविषयानुसारं मनोमयप्रपञ्चः भवति। यदि भाग्यप्रपञ्चः नास्ति तर्हि कुत्र अस्ति, कथं भवति मनोमयप्रपञ्चः? अतः भाग्यप्रपञ्चः न व्यर्थः, न व्यर्थः इति अस्माभिः उत्तररूपेण उक्तम् अस्ति। अनन्तरम् अस्माभिः उक्तं 37तमश्लोके, भाग्यवस्तुनः यदि भवतु, भाग्यवस्तूनि भवन्तु, तथापि तैः किमपि प्रयोजनं नास्ति चेत् भवतु, वैयर्थ्यमस्तु, भाग्यवस्तुनः वैयर्थ्यमस्तु, निष्फलत्वमस्तु, किं तर्हि? यद्यपि वैयर्थ्यमस्ति भाग्यवस्तुनः, तथापि भाग्यवस्तुनः वारयितुं, निषेधं कर्तुम् अस्माभिः न शक्यते। वयम् असमर्थाः। कथं भाग्यवस्तूनां निषेधं कर्तुं शक्यते? तत्तु ईश्वरेण सृष्टं। भाग्यवस्तुनः भाग्यप्रपञ्चः ईश्वरेण सृष्टः। अतः तेषां वारणम् अस्माभिः न शक्यते, वयम् असमर्थाः एव। यद्यपि वस्तूनां प्रयोजनं नास्ति, तथापि भाग्यविषयाणां सत्ता अस्ति एव। भाग्यविषयाणां सत्ता अस्ति एव, सत्त्वमस्ति तेषां। कोऽपि विषयः भवतु, विषयस्य सत्ता
न तु प्रयोजनादीना। कथं विषयस्य अस्तित्वम् अस्माभिः ज्ञायते? प्रमाणेन, प्रमाणेन एव सिद्ध्यति। कोऽपि विषयः अस्तु, अस्ति या नास्ति इति तत्तु प्रमाणेन सिद्ध्यति। यद्यपि प्रयोजनं नास्ति भाग्यवस्तुना, तथापि प्रत्यक्षादिप्रमाणैः सिद्धस्य भाग्यविषयस्य भाग्यवस्तुनः अभावः कथं भवति, कथं प्रसज्यते? न। अतः भाग्य प्रपञ्चः यद्यपि भाग्यप्रपञ्चस्य वैयर्थ्यम् अस्ति, तथापि तेषां वारणं कर्तुं न शक्यते। उक्त्वा अनन्तरं एतत् मानसं द्वैतम्। अत्रापि पूर्वपक्षिणा एकः उपायः उच्यते। मानसं द्वैतं मनोमय प्रपञ्चः यदि बन्धकारणं भवति, तर्हि तन्निरोधेन शाम्यति, शान्तः भवति। तदर्थं किं कर्तव्यं? तदर्थं योगाभ्यासः कर्तव्यः। समाधिम् अभ्यासेत्, समाधि अभ्यासः कर्तव्यः। ब्रह्मज्ञानेन किं प्रयोजनं? ब्रह्मज्ञानेन किं सिद्ध्यति? यदि मानसं द्वैतं, जीवसृष्टद्वैतं, मानसद्वैतम् एव बन्धकारणं, तद् निवारणार्थं किं करणीयम्? अभ्यसेत्। किं? योगं। कं योगम् अभ्यसेत्। तेन मनसः शान्तिः, मनसि शान्तिः भवति, मनः शाम्यति। ब्रह्मज्ञानेन किं प्रयोजनं वद? यदि बन्धनिवृत्ति रूपफलं योगेन सिद्ध्यति, तर्हि ब्रह्मज्ञानस्य किं प्रयोजनं? ब्रह्मज्ञानेन प्रयोजनं नास्ति इति। ब्रह्मज्ञानेन प्रयोजनं नास्ति, शास्त्रेणापि प्रयोजनं नास्ति, सम्प्रदायेनापि प्रयोजनं नास्ति इति ते सर्वे अनर्थाः इति तदेव पूर्वपक्षी नः मनसि वर्तते। अतः तेषां प्रयोजनं नास्ति। ब्रह्मज्ञानेन किं प्रयोजनं? यदि ज्ञानेन कोऽपि किमपि प्रयोजनं नास्ति, तर्हि शास्त्र अध्ययनेन किं प्रयोजनं? शास्त्रमपि व्यर्थं। शास्त्रं व्यर्थम् इत्युक्ते प्रमाणं व्यर्थं, शास्त्रप्रमाणं व्यर्थम्। यदि शास्त्रस्य प्रमाणत्वं निराक्रियते, तर्हि शास्त्रं प्रमाणरूपेण न आवश्यकं। तर्हि किमर्थं वयं अस्माभिः शास्त्रं पठनीयं? किमर्थं शास्त्र अध्ययनं वयं कुर्मः? सर्वे योगाभ्यासं कृत्वा आत्मशान्तिं प्राप्नुमः इति पूर्वपक्षी वदति। भवतु, शान्तिः भवति अभ्यासेन, योगाभ्यासेन, समाधि अभ्यासेन, ज्ञानं विना समाधि अभ्यासेन। अत्र समाधि अभ्यासः इत्युक्ते ज्ञानं विना, ज्ञानरहित समाधि अभ्यासेन शान्तिः भवति एव। ज्ञानरहित समाधि अभ्यासेन यदा यम नियम आसन प्राणायाम प्रत्याहार ध्यान समाधि इति अष्टांग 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 योगेन यदि मनसः शान्तिः भवति, तत्र
तत्र शास्त्रं नास्ति, शास्त्रपठनं नास्ति, शास्त्राध्ययनं नास्ति, ब्रह्मज्ञानमपि नास्ति। ब्रह्मज्ञानं विना, ब्रह्मणः ज्ञानं विना समाधि अभ्यासेन यदि शान्तिः भवति, तत् सा शान्तिः तु तात्कालिका शान्तिः एव, तात्कालिकशान्तिरूपेण एव भवति। द्वैतस्य उपशमे या शान्तिः भवति सा एव शान्तिः, तत्तु समाधिकाले एव भवति। अनन्तरं पश्चात्, समाधेः पश्चात् किं भवति? पुनः मनसि अशान्तिः भवति एव। अतः ब्रह्मज्ञानेन किं प्रयोजनम् इति भवतः आक्षेपः न स्वीकर्तुं शक्नुमः इति वेदान्तडिण्डिमः, वेदान्तानां डिण्डिमः घोषः वर्तते इति वेदान्तः उपनिषद् वदति। ब्रह्मज्ञानं विना, ब्रह्मज्ञानं विना मोक्षः न सिद्ध्यति। तात्कालिकशान्तिः तत्तु अभ्यासेन, किन्तु मोक्षरूपशान्तिः, मोक्षरूपशान्तिः स्वरूपशान्तिः, स्वरूपशान्तिः तु ब्रह्मज्ञानेन एव सिद्ध्यति, न तु अन्यैः साधनैः। ज्ञात्वा देवं मुच्यते सर्वपाशैः इति श्वेताश्वतरोपनिषद्, श्वेताश्वतरोपनिषद् वदति। तत्र ज्ञात्वा देवं मुच्यते, एवम् एव सर्वासु उपनिषत्सु उक्तमस्ति, ब्रह्मज्ञानेन एव, न कर्मणा न प्रजया धनेन त्यागे नैके। त्याग इत्युक्ते सर्वकर्म संन्यास, ज्ञानपूर्वक, ज्ञानेन सर्वकर्म संन्यास, तेन एव त्यागेनैके अमृतत्वं मानुषुः इति। ज्ञानेन एव मोक्षः सिद्ध्यति। ब्रह्मविदात् परम् आप्नोति, यः ब्रह्मवित् सः परम् आप्नोति। ब्रह्मवित् ब्रह्मैव भवति। यत् सुखं तेन अनुभूयते ब्रह्मविदा, आत्मसुखं, तत्सुखं तु न तु लौकिकं न वैषयिकं, तत्तु आत्मसुखं, स्वरूपसुखं। स्वरूपसुखं कथं सिद्ध्यति? ब्रह्मज्ञानं विना न सिद्ध्यति। अतः ज्ञानं, ब्रह्मज्ञानम् आवश्यकम् इति सिद्धम् भवतु। अतः द्वैतम् एव, द्वैतप्रपञ्चः एव बन्धरूपेण वर्तते। अतः किं कर्तव्यम्? उच्यते, इदं जगत् केन उत्पादितं? भगवता, ईश्वरेण उत्पादितम्, ईश्वरेण सृष्टम्। तत्र भवति इदं जगत् अस्ति, प्रपञ्चः अस्ति, प्रपञ्चस्य सत्त्वे द्वैतस्य हानिः भवति, द्वैतम् आपद्यते। प्रपञ्चः अस्ति, द्वैतं जगत् अस्ति, कुत्र अस्ति, कथं भवति अद्वैतम्, अद्वैतत्वं, ब्रह्मणः अद्वैतत्वं बाधते इति चेत् न, कथं? दृश्यमानः इदं जगत् मिथ्या, दृश्यमानमिदं जगत् मिथ्या एव। अतः उच्यते, ईश्वर सृष्टे अनिवृत्ते अविनष्टे सति अपि इदं जगत् मृषात्मतां बुद्ध्वा, जगतः मृषात्मतां बुद्ध्वा जगत् मिथ्या इति
निश्चित्य यथा दर्पणे दृश्यमानं मुखं मिथ्या न तु वास्तविकं मुखं तत्तु प्रतिबिम्बितमुखं तद्वत् इदं जगत् मिथ्या इति जगतः मृषात्मतां बुद्ध्वा ब्रह्मबोधुं ब्रह्म ज्ञातुं शक्यम् एव। अतः अद्वैतं ब्रह्म सत्यमेव। यद्यपि जगत् वर्तते अस्ति ईश्वरेण सृष्टं जगत्, तथापि अद्वैतस्य हानिः न भवति। कथं भवति, कथं सिद्ध्यति अद्वैतम्? इदं जगत् मिथ्या, इदं जगत् मिथ्या, मिथ्या, मिथ्या जगत्, मिथ्या जगतः अधिष्ठानरूपेण ब्रह्म वर्तते। अतः ब्रह्म एव सत्यं, ब्रह्म एव नामरूपात्मक जगत्, नामरूपात्मकेन भवति। नामरूपात्मकम् इदं जगत् ब्रह्म एव अस्ति। नामरूपात्मकमिदं जगत् ब्रह्म एव। अतः नामरूपे असत्वे, नामरूपे असत्वे सति किं सत्यं? ब्रह्म एव सत्यम्। अतः ब्रह्म एव सत्यम् इति ईश्वर सृष्ट इदं द्वैतस्य विनाशम् अकृत्वा एव सिद्ध्यति इति वस्तुवादिनः, वस्तु ऐक्यवादिनः, ब्रह्म जीव ब्रह्म ऐक्यवादिनः, वेदान्तिनः वदन्ति। अत्र अत्र एका शंका क्रियते। यदि द्वैतस्य द्वैतस्य अद्वैत ज्ञानं प्राप्तुं, यदि द्वैतस्य द्वैत ज्ञानस्य द्वैत ज्ञानम् आवश्यकं, द्वैत ज्ञानं द्वैतस्य विवरणम् एव अद्वैत ज्ञानं प्राप्तुम् उपकरोति। द्वैतस्य मिथ्यात्व ज्ञानं न इति शंका क्रियते। द्वैतस्य द्वैत प्रपंचस्य मिथ्यात्व ज्ञानं कथं? ब्रह्म ज्ञानं भवतु। ब्रह्म ब्रह्म इति अद्वैतं ब्रह्म, एकं ब्रह्म। यदि सर्वं ब्रह्म यद्वैतम् अस्ति तर्हि अद्वैतं ब्रह्म अस्ति। यदि सर्वेषाम् अद्वैत ज्ञानम् अस्ति चेत् कापि समस्या नास्ति। किन्तु द्वैत बुद्धिः अस्ति, अतः एव संसारः। अतः ब्रह्मज्ञानं कदा आवश्यकं भवति? यत्र द्वैत बुद्धिः अस्ति तत्रैव अद्वैत बुद्धिः, अद्वैत ज्ञानम् आवश्यकम्। ब्रह्मज्ञानं प्राप्तुम्, अतः ब्रह्मज्ञानं प्राप्तुं द्वैतस्य अपेक्षा अस्ति। ब्रह्मज्ञानं प्राप्तुं द्वैतस्य अपेक्षा अस्ति। कथं ब्रह्मज्ञानं केनापि लभ्यते? ज्ञानं तु गुरुमुखात् एव, शास्त्रैः एव भवति ज्ञानं। किन्तु प्रलये किं भवति? कल्पान्ते प्रलयकाले इदं जगत् ब्रह्मणि एव विलीयते। अव्यक्तं भवति इदं जगत्। अव्यक्तादीनि भूतानि व्यक्तमध्यानि, अर्थात् अव्यक्तनिदान्येव इति गीतायामपि उक्तं। प्रलयकाले कल्पान्ते द्वैतप्रपञ्चः कुत्र अस्ति? ब्रह्मणि एव वर्तते, विलीयते अव्यक्तरूपेण। तत्र अद्वैतमेव अस्ति, अद्वैतं ब्रह्म एव अस्ति, सदैव अस्ति। अतः अद्वैत ब्रह्म एव अस्ति प्रलयकाले।
प्रलये विरोध द्वैत अभावे प्रलय काले द्वैतम अद्वैत ब्रह्म एव अस्ति भवतु तत्र जीवानां का स्थितिः जीवाः अपि सूक्ष्मरूपेण तत्र वर्तते एव अव्यक्तरूपेण वर्तते जीवानां मोक्षसिद्धिः न भवति प्रलयकाले आगामी सृष्टिकाले सर्वे पुनः आयन्ति एव भिन्न भिन्न जीव प्राणी रूपेण आयन्ते आयन्ति एव पुनः अतः द्वैत अद्वैत ज्ञानं कदा भवति द्वैत प्रपञ्चे एव द्वैत जगति एव अद्वैत ज्ञानं भवति गुरुशास्त्रादि अभावतः न सिद्ध्यति मोक्षः अद्वैत ज्ञानं प्रलयकाले ब्रह्म एव अस्ति अतः अद्वैत ज्ञानं लभ्यते इति केनापि उच्यते तर्हि वयं वदामः प्रलयकाले गुरुः नास्ति शास्त्रमपि नास्ति अतः तेषाम् अभावात् तत्र ज्ञानमपि अद्वैत ज्ञानम् अद्वैतं बोद्धुम् अद्वयं बोद्धुं न शक्यम् अतः यदा गुरुः अस्ति शास्त्रम् अस्ति तदा एव अद्वयं परं ब्रह्म ज्ञातुं शक्यते अतः गुरुणां शास्त्रादीनाम् अभावात् अद्वयं परं ब्रह्म ज्ञातुं न शक्यते प्रलयकाले गुरुः नास्ति शास्त्रमपि नास्ति जीवानां मोक्षस्थितिः अपि नास्ति यदा जीवानां जन्म भवति जीवः अस्ति यदा द्वैत ज्ञानम् अस्ति द्वैत ज्ञान निवृत्ति द्वारा एव अद्वैत ज्ञानम् अपेक्षते अतः अद्वैत ज्ञानं तथा ज्ञानेन मोक्षः तु स्थितिसमये एव भवति न तु प्रलयकाले अतः प्रलयः उपायः न भवति अद्वैत ज्ञान प्राप्तये इति एवमपि चिन्ता अस्ति प्रलयकाले सर्वाणि वस्तूनि विलीयन्ते ब्रह्मणि एव अतः अद्वैतम् एव भवति इति चिन्ता अपि अस्ति जनानां मध्ये तन्निवृत्तये एव आचार्येण अत्र उक्तम् अस्ति प्रलयकाले अद्वैत ज्ञानं न सिद्ध्यति स्थितिसमये एव यदा प्रमाणम् अस्ति गुरुः प्रमाणम् अस्ति प्रमाण प्रतिपादकः गुरुः यदा भवति तदा एव अद्वैत ज्ञानेन मोक्षः सिद्ध्यति अद्वयं कदा बोद्धुं शक्यं स्थितिसमये एव प्रलयकाले विरोधी द्वैत अभावे यद्यपि द्वैतं न वर्तते प्रलयकाले तथापि अद्वयं बोद्धुं न शक्यं किमर्थं कः अस्ति जीवः न सन्ति जीवः नास्ति एव अव्यक्तरूपेण वर्तते कथम् अद्वयं बोद्धुं शक्यं न इति अतः अद्वैतसिद्धिः कदा भवति द्वैत नित्यात्वे सति अपि अद्वैतसिद्धिः द्वैतप्रपञ्चस्य सत्त्वे अपि अद्वैतसिद्धिः द्वैतप्रपञ्चस्य मिथ्यात्वात् अतः इदम् ईश्वरेण सृष्टम् इदं जगत् ईश्वर निर्मितम् इदं जगत् अबाधकम् अपि भवति साधकमपि भवति अबाधकमपि भवति साधकम् इदं जगत् द्वैतं जगत् मिथ्याति निश्चये कृते तत् ज्ञानं द्वैतस्य
प्रतिकूलं न भवति, अतः अबाधकं न भवति। साधकम् एव गुरुः अस्ति, शास्त्राणि सन्ति, अतः अद्वैत ज्ञान उत्पत्तेः साधकं भवति। अतः ईश्वर निर्मितम् इदं द्वैतं जगत् अबाधकं साधकं च। अतः अपनेतुम् अतः अतः इदं जगत् अपनेतुं निराकर्तुम् अशक्यम्, निराकर्तुम् अशक्यम्, अपनेतुम् अशक्यम्, निराकर्तुम् अशक्यम्। अतः इदं जगत् ईश्वरनिष्ठम् इदं जगत् केनापि निराकर्तुं न शक्यम्, वयं न समर्थाः। किमर्थं द्विष्यते, किमर्थं द्वेषः क्रियते? इदं जगत् इदं जगत् इदं द्वैतं जगत् बन्धकारणम् इति निश्चये कृते। कथं? ज्ञानेन। द्वैतस्य मिथ्यात्वे सति एव अद्वैतसिद्धिः। अतः वास्तविकतया इदं द्वैतम् इदं जगत् सत्यरूपेण न वर्तते, मिथ्यात्वेन वर्तते। तदेव ज्ञानं। तद् ज्ञानं प्राप्य मिथ्यात्मक इदं जगत् मिथ्यात्मकमिदं जगत् कथं कथं द्वेषवस्तु भवति? न भवति। किमर्थं द्वेषः क्रियते? न आवश्यकम्। यद्यपि इदं जगत् निराकर्तुम् अशक्यं, तथापि द्वेषः अपि न आवश्यकः। इदं सर्वं मिथ्या, इदं जगत् मिथ्या इति निश्चये सति किमपि द्वैतं बाधकं न भवति, साधकमेव भवति। अतः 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 जीवद्वैतं जीवेन सृष्टं द्वैतं तत्र ईश्वरस्य ईश्वरेण सृष्टद्वैतस्य ईश्वरेण सृष्टद्वैतस्य ईश्वरेण सृष्टद्वैतेन कोऽपि किमपि कोऽपि हानिः ईश्वरेण सृष्टद्वैतेन तस्य विरोधरूपेण नास्ति। ईश्वरसृष्टद्वैतं भवतु, तत् तु न तु बन्धकारणं, जीवसृष्टय द्वैतमेव बन्धकारणम्। अतः किमर्थम् ईश्वरसृष्टद्वैतस्य निराकर्तुं प्रयत्नः क्रियते? प्रयत्नः निराकर्तुम् अपि न शक्यते, अतः प्रयत्नः अपि व्यर्थः एव। जीवसृष्टद्वैतस्य एव अपनयनं कर्तुं शक्यं, न तु ईश्वरसृष्टस्य। अतः ईश्वरसृष्ट इदं जगत् तत्तु न बन्धकारणं। किमर्थं द्वेषः क्रियते तत्प्रति इति? जीवद्वैतं भवतु, ई जीवद्वैतमेव, अतः जीवद्वैतमेव बन्धकारणम् इति निश्चितं भवति। तत्रापि जीवद्वैतस्य द्विविधम् अस्ति, द्विप्रकारम् अस्ति। जीवद्वैतमपि द्विप्रकारम् अस्ति। किं तत् इति पृच्छेत्? अशास्त्रीयं द्वैतं, शास्त्रीयं द्वैतम् इति। अशास्त्रीयं शास्त्रम् इत्युक्ते शास्त्रविरुद्धं, शास्त्रीयं शास्त्रसम्मतम्। अतः जीवसृष्टद्वैतस्य अपि द्विप्रकारं भवति। शास्त्रीयं द्वैतं, शास्त्रीय द्वैतेन प्रयोजनमस्ति। किं प्रयोजनं? शास्त्रीयानि साधनानि, शास्त्रानुसारेण शास्त्रीयानि यानि उपायानि शास्त्रैः उक्तानि तान् अनुसृत्य एव ब्रह्मज्ञानं
लभ्यते। अतः शास्त्रीयानि साधनानि भवन्ति। आत्मब्रह्म विचारः, जीवब्रह्म विचारः, जीवब्रह्म विचारः कथं भवति, कथं विचारः कथं कर्तुं शक्यते, कः उपायः, शास्त्रमेव। अतः शास्त्रेण प्रतिपादितम् एव जीव ब्रह्म ऐक्यम्। अतः बुद्धे तत्त्वे शास्त्रेण यत् प्रतिपादितं तत् तत्त्वं तत् विज्ञाते सति, विज्ञाते सति इत्युक्ते तत् तत्त्वं सम्यक् ज्ञात्वा तदनन्तरं शास्त्रस्य किमपि प्रयोजनं नास्ति। अतः त्याज्यमेव, हेयमेव। यावत् ब्रह्मज्ञानं न भवति तावत् शास्त्राणां प्रयोजनमस्ति। ज्ञानादनन्तरं, ज्ञानात् पश्चात् शास्त्रस्य, यद्यपि शास्त्रेण वयं ज्ञानं प्राप्नुमः तथापि ज्ञानादनन्तरं शास्त्रस्य किमपि प्रयोजनं नास्ति इति कृत्वा तेषामपि किं करणीयं, त्याज्यं, हेयम् एव। अतः द्वैतस्य प्रयोजनमस्ति। तस्य तेषामपि प्रयोजनं यावत् पर्यन्तम् इति ज्ञात्वा तेषाम् उपायरूपेण सम्यक् प्रयुज्य अनन्तरं फलं लब्ध्वा तेषामपि त्याज्यं हेयम् इति। अतः शास्त्राणि अधीत्य अग्रिमश्लोके यः मेधावी अस्ति, शास्त्राणि अधीत्य, शास्त्रं पठित्वा, अध्ययनं कृत्वा, शास्त्राणाम् अध्ययनं कृत्वा, अभ्यासः अपि, यः अभ्यासः उपायः, ब्रह्मज्ञान अभ्यासः उपायः उक्तः, तदपि सम्यक् कृत्वा तेन ब्रह्मज्ञानं प्राप्य अनन्तरं किं कर्तव्यम्? उल्कावत्, यथा काष्ठः, अर्धदग्धकाष्ठः भवति, तेन किं प्रयोजनं? काष्ठानां प्रयोजनं तदनन्तरं प्रयोजनं नास्ति अर्धदग्धकाष्ठानाम्। अतः यथा अर्धदग्ध काष्ठं त्यजति तद्वत् शास्त्राणामपि त्यागः कर्तव्यः। अतः ब्रह्मज्ञानपर्यन्तं शास्त्रं सार्थकं भवति, शास्त्रस्य प्रयोजनमस्ति। तदेव शास्त्रं ज्ञानानन्तरं निरर्थकं भवति। शास्त्रं प्रमाणरूपेण वर्तते ब्रह्मज्ञानप्राप्ते, अनन्तरं प्रमाणेन किं प्रयोजनं, तदपि हेयम् एव इति। अतः बुद्धिमान् पुरुषः, मेधावी किं करोति? यावत् पर्यन्तं ज्ञानं न लभ्यते तावत् पर्यन्तं शास्त्राणि अधीत्य ज्ञानप्राप्ते सति तानि अपि त्यजति। अतः ग्रन्थस्य एषः श्लोकः संप्रदाये पुनः पुनः उच्यते। ग्रन्थमभ्यस्य मेधावी ज्ञानविज्ञान तत्परः, विवेकचूडामण्यामपि आचार्यान् वर्तते ग्रन्थजालं वनारण्यमिति। शास्त्रस्य किं प्रयोजनं? ज्ञानमेव प्रयोजनं। शास्त्रमपि, शास्त्रवासना अपि इति एक वासना एव, तदपि बन्धकारणं भवति। अतः ज्ञानविज्ञानात्, ज्ञानम् अनन्तरं विज्ञानं, ज्ञानम् अपरोक्षज्ञानं यः प्राप्तुम् इच्छति सः ग्रन्थं सम्यक् अभ्यस्य मेधावी बुद्धिमान् पुरुषः। अनन्तरं किं करणीयं? तेन फलालमिव अशेषतः समग्रं
त्यक्तव्यं तेन फलालमिव धान्यार्थी त्यजेत् ग्रन्थम् अशेषतः इति समग्रं ग्रन्थं शास्त्रं त्यक्तव्यं तेन सः एव बुद्धिमान् पुरुषः प्रमाणस्य प्रयोजनं ज्ञात्वा सम्यक् प्रयुज्य ज्ञानं लभ्य अनन्तरं तस्यापि त्यागः कर्तव्यः येन त्यजति तत् त्यज इति महाभारते अपि उक्तम् अस्ति सः एव तम् एव सः धीरः ब्राह्मणः सत्त्वगुणप्रधानः सः धीरः एवं विज्ञाय एवं सम्यक् ज्ञानं प्राप्य ज्ञानवान् भवति सः तेन तेन बहूनि शब्दानि शास्त्रवाक्यानि तेन अध्ययनं न करणीयः किं प्रयोजनं तत्तु विज्ञापनम् एव आत्मज्ञानप्राप्तये शास्त्रं प्रमाणरूपेण वर्तते अतः बुद्धिमता बहूनां शास्त्राणाम् अध्ययनं कृत्वा ज्ञानं प्राप्य अनन्तरं सः शास्त्रे पुनः न शास्त्रेषु शास्त्रचर्चासु पुनः सः न प्रवर्तेत यदि क्रियते चेत् तत्तु इन्द्रियाणाम् एव शमः भवति विज्ञापनम् एव तत् प्रयोजनं नास्ति तदेव उक्तमस्ति विज्ञापनम् इति वागीन्द्रियस्य विज्ञापनम् इत्युक्ते वागीन्द्रियस्य शमजनकं शमः एव जायते वागीन्द्रियस्य तत् शास्त्रमपि कारणं भवति यद्यपि शास्त्रम् आवश्यकम् ज्ञानसिद्धये तथापि अनन्तरं ज्ञानप्राप्त्यनन्तरं ब्रह्मज्ञानप्राप्त्यनन्तरं तस्यापि त्यागः कर्तव्यः इति उक्तमस्ति नो चेत् तत्तु वागीन्द्रियस्य विज्ञापनं भवति श्रमजनकं भवति बन्धहेतुः भवति शास्त्रमपि बन्धहेतुः भवति अतः अन्यावाचो विमुञ्चत अमृतस्य एष हेतुः इति कठोपनिषदि अपि क्षम्यताम् इति मुण्डकोपनिषदि अपि उक्तमस्ति कठोपनिषदि उक्ति अस्ति यच्छेद्वाङ् मनसि प्राज्ञः इति अतः उपनिषद् वाक्यमपि अत्र प्रतिपाद्य आचार्येण उक्तमस्ति मुमुक्षः आत्मज्ञानार्थं प्रयत्नं कुर्युः कृत्वा ज्ञानं प्राप्य अनन्तरं शास्त्रस्यापि त्यागः अवश्यं कर्तव्यः तवेवैकं जानत आत्मानम् अन्यावाचो विमुञ्चत इति मुण्डक उपनिषद् इति मुण्डक उपनिषदि वाक्यं वर्तते यच्चेवाद् मनसि इति कठोपनिषदि गुरुमुखात् आत्मज्ञानं प्राप्य अनन्तरं प्राप्य शास्त्रस्य अध्ययनं सम्यक् कृत्वा ज्ञानं प्राप्य वागादीनाम् इन्द्रियाणां सम्यक् मनसि कृत्वा ततः आत्मनि एव स्थापयेत् मनः आत्मनि एव स्थापयेत् अतः यावत् पर्यन्तम् आत्मज्ञानोत्पत्तिपर्यन्तं शास्त्रम् अभ्यसनीयम् अनन्तरं त्यक्तव्यम् इति मन्त्रद्वयेन उपनिषद् कठोपनिषद् मुण्डकोपनिषद्
मन्त्रद्वयेन निरूपितम् अस्ति। भवतु अतः शास्त्रीयं द्वैतं जीवसृष्ट शास्त्रीय द्वैतं शास्त्रीय द्वैत विषये चर्चा एतावत् 48 तमश्लोक पर्यन्तं भवति। अनन्तरं शास्त्रीयद्वैतस्य विचारं कृत्वा अशास्त्रीयद्वैतस्य विचारः आरभ्यते 51 तम श्लोकतः। अशास्त्रीयं द्वैतं तदपि द्विधा भवति, मन्दं तीव्रं मन्दम् इति। तीव्रं मन्दम् इति तत्रापि किं तीव्रम् इति पृच्छेत्। कामक्रोधादिकं तीव्रं द्वैतं मनोराज्यं मन्दं द्वैतम् इति। तीव्रद्वैतं मन्दद्वैतम् इति अशास्त्रीयद्वैतं द्विविधं भवति। कामक्रोधादिकम् इत्युक्ते कामः, क्रोधः, लोभः, मदः, मात्सर्यम् इति ये दोषाः सन्ति, षट् दोषाः, षट् रिपवः, ते अवश्यं जेतव्याः। मानसं द्वैतं मनोराज्यम् अपि अस्ति अन्यं द्वैतं, तत् मन्दम् इति उच्यते। उभयम् इत्युक्ते मन्दं तीव्रं ते मन्दं द्वैतम् इति शास्त्रीयद्वैतं ते तत्त्वबोधात् प्राङ् निवार्य बोधसिद्धये। उभयं बोधसिद्धये, उभयं बोधसिद्धये, ज्ञानप्राप्तये तत्त्वबोधनात् ज्ञान परमात्मतत्त्वविज्ञानात् पूर्वमेव प्राकेव त्याज्यं निवार्यम् इत्युक्ते त्याज्यं बोधसिद्धये त्याज्यं त्यक्तव्यम्। अशास्त्रीयं द्वैतं त्यक्तव्यम्। द्वैतस्य त्यागः कर्तव्यः, तद्विना मोक्षः न सिद्ध्यति। अतः बोधनात् प्राक्, तत्त्वबोधनात्, आत्मबोधनात्, ब्रह्मतत्त्वबोधनात् पूर्वमेव बोधसिद्धये आत्मज्ञानप्राप्तये एव अशास्त्रीयं द्वैतं निवार्यं त्यक्तव्यम्। केन? साधकेन। अतः तत्र उपायः अपि उक्तः। कामादीनां त्यागः कथं भवति? शमेन, शमः उपायः भवति। मनोराज्यस्य त्यागः कथं भवति? समेन, समाहितत्वम् इति श्रुतं। कुत्र? शास्त्रेषु। शास्त्रे हि उपायाः अपि उक्ताः। शास्त्रे हि उभयं त्यक्तव्यं। कदा त्यक्तव्यं? न तु तत्त्वबोधात् अनन्तरं, तत्त्वबोधात् प्राक् एव। यदि उभयं वर्तते तर्हि ज्ञानं न लभ्यते। अतः तत्त्वज्ञानात् प्राक् एव उभयं त्यक्तव्यं, त्याज्यम् एव। तेन एव बोधसिद्धिः भवति, नो चेत् न भवति। मलरूपेण अशास्त्रीयं द्वैतं वर्तते। अतः ते त्यक्तव्ये, ते निवार्ये तत्त्वबोधात् प्राक्। बोधात् ऊर्ध्वम् अनन्तरं, बोधात् ऊर्ध्वं तद् हेयं, पूर्वमपि हेयं ज्ञानसिद्धये, ऊर्ध्वमपि ज्ञेयं तद् द्वैतं, द्वैतद्वयं ज्ञेयं हेयं, तद्वैतं हेयं। किमर्थं? जीवन्मुक्तिसिद्धये। ते द्वैते तीव्रद्वैतं मन्दद्वैतम् इति अशास्त्रीयद्वैतं, पूर्वं शास्त्रज्ञानात् पूर्वं
अशास्त्रीयं द्वैतं त्यक्तव्यम् बोधात् ऊर्ध्वम् अपि त्यक्तव्यं हेयम् पूर्वं ज्ञानसिद्धये पश्चात् जीवन्मुक्तिसिद्धये नो चेत् जीवन्मुक्ति युक्तिः न सिद्ध्यति अतः ज्ञानोत्पत्तेः अनन्तरं जीवन्मुक्तिसिद्धये इदं मानसं जगत् द्वैतं हेयं त्याज्यम् नो चेत् जीवन्मुक्तिः न सिद्ध्यति कामादि क्लेशबन्धेन युक्तस्य पुरुषस्य मुक्तित्वं न सिद्ध्यति यः पुरुषः कामादि क्लेशेन युक्तः भवति तस्य मुक्तिः न भवति अतः बद्धस्य मुक्तिः न भवति मुक्ति अभावात् मुक्ति मुक्तिः न सिद्ध्यति मुक्ति अभावात् सः संसारे एव सरति अतः यद्यपि शास्त्रज्ञानम् अस्ति तथापि अशास्त्रीय द्वैतस्य सत्त्वे मोक्षः न सिद्ध्यति अतः इयं जीवन्मुक्तिः यदि यदि कोऽपि वदति जीवन्मुक्तिः मा भूत् जन्म अभावे अहं कृति एव इति अहं जीवन्मुक्तः भवितुं न इच्छामि किन्तु संसारः पुनः जननं न भवेत् मम केवलं विदेहमुक्तिः एव पर्याप्ता इति कोऽपि वदति तद तमपि तेषां प्रति अपि तस्य प्रति अपि अस्माभिः उक्तं यत् जीवन्मुक्तिः अवश्यं सम्पादनीया यत् जन्मनः अभावे जीवन्मुक्तिः मा भूत् इति यदि त्वया उच्यते तर्हि संसारप्राप्तिः भवति एव संसारप्राप्तिः भवति एव यथा स्वर्ग स्वर्गप्राप्तिः स्वर्गं गत्वा किं भवति जीवस्य स्वर्गं गत्वा तत्र पुण्यफलम् अनुभूय तदनन्तरं क्षीणे पुण्ये मर्त्यलोकं विशति जीवः तद्वत् एव यदि जीवन्मुक्तिः न संभवति तर्हि विदेहमुक्तिः अपि न संभवति जीवन्मुक्ति विदेहमुक्ति इति वास्तविकतया न तु द्विप्रकारमुक्तिः अस्ति यः जीवन्मुक्तिः सः एव शरीरपतनानन्तरं जीवन्मुक्तिः भवति अतः जीवन्मुक्तिः अवश्यं सम्पादनीया अतः उक्तमस्ति यदा यदा क्षयाति दोषेण स्वर्गलोकस्य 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 प्राप्तिः वर्तते भवति कदा मरणानन्तरं स्वर्गलोकप्राप्तिः पुण्यवान् पुण्यवान् प्राप्नोति स्वर्गलोकं प्राप्नोति पुण्यः एव स्वर्गप्राप्ति हेतुः अतः पुण्यलोकं प्राप्नोति पुण्यवान् तत्रापि गत्वा क्षीणे पुण्ये किं भवति तस्य मर्त्यलोकम् एव पुनः आगच्छति अतः स्वर्गलोकम् अपि दोषसहितम् एव इत्युक्ते दोषरूपः कामः इति सिद्धः भवति कोऽपि कामः भवतु कामः स्वर्गलोकप्राप्तिकामः भवतु अथवा इहलोक यः कामः वर्तते भवतु ते सर्वे दोषरूपाः एव कोऽपि कामः भवतु तत्सिद्धिः स्वर्गलोके भवतु अथवा इहलोके तत्तु दोषरूपः एव अतः अवश्यं कामः त्यक्तव्यः एव यदि कामः वर्तते तर्हि जीवन्मुक्तिः न सिद्ध्यति अतः कामादिः न हीयते किमर्थं न त्यज्यते
कामादिदोषः अत्यन्तं दोषभूताः एव कामादयः। अतः किमर्थं न ईयते, किमर्थं न त्यज्यते, त्यजतु इति। यदि कामादीन् न त्यजति, संपूर्णतया न त्यजति, निःशेषं न त्यजति, तथा तर्हि भवतः आचरणं कथं भवति? भवतः आचरणं शास्त्रविरुद्धं भवति। यदि कामादि कामादि न त्यजति तर्हि भवतः आचरणं शास्त्रविरुद्धं भवति। शास्त्र कर्मशास्त्र कर्मशास्त्रातिलङ्घिनः भवन्ति। यथेष्टाचरणं कामादीनां त्यागम् अकृत्वा यदा यथेष्टाचरणं करोति चेत् तर्हि शास्त्रातिलङ्घिनः भवन्ति। अतः कामादीनां त्यागः कर्तव्यः जीवन्मुक्तिसिद्धये, ज्ञानप्राप्त्यनन्तरं जीवन्मुक्तिसिद्धये इति। यदि न त्यजति तर्हि कः भेदः भवति? अशुचिभक्षणेषुणां कः भेदः भवति? तत्त्वदृशाम् अशुचिभक्षणेषुणां च कः भेदः अस्ति? तयोः शुन तुल्यः भवति ज्ञानी, तत्त्वज्ञानी। कामं न त्यक्त्वा यथेष्टाचरणं करोति, यथेच्छं कर्म करोति। यथा शुनकाः अशुचीन् पदार्थान् खादन्ति, तद्वत् तत्त्वज्ञानी अपि यथेष्टाचरणं करोति, सः शुनकतुल्यः भवति। शुनकतुल्यः भवति। अतः तत्त्वज्ञानेन किं प्रयोजनं? तत्त्वज्ञानं निरर्थकं भवति, अनर्थकारणं भवति। अतः बोधात् पुरा, ज्ञानात् पुरा, मनोदोषात् कष्टम् अनुभवति सः। इदानीं ज्ञानं प्राप्य लोकनिन्दा अपि तस्य भवति। ब्रह्मज्ञानात् पूर्वं मनोदोषात् संसारे कष्टम् अनुभवति, क्लिश्नासि। अनन्तरं इदानीं ज्ञानात् परं तस्य का स्थितिः? अशेषलोकनिन्दा भवति। ब्रह्मज्ञानं प्राप्य अपि एषः तत्त्वज्ञानी कथम् आचरति पश्यतु इति लोकाः निन्दन्ति। अहो बोधवैभवम् इति अहो बोधवैभवम्, बोधस्य का महिमा पश्यतु इति तान् दृष्ट्वा सर्वे लोकाः असन्ति एव। अतः किं करणीयं? अशास्त्रीयं द्वैतं, कामादीन् अशास्त्रीन् द्वैतं त्यक्तव्यम्। कामादीनाम् अशास्त्रीय द्वैतानां कामादीनां त्यागः कर्तव्यः इति। तत्त्ववित् ब्रह्मज्ञानी यदि कामादीनां त्यागः न करोति तर्हि विरागादितुल्यत्वं प्राप्नोति, साम्यं भवति। वराहादीनां यदि यथेष्टमाचरति तर्हि वराहादीनि नीचप्राणी तुल्यत्वं प्राप्नोति। अतः एषा स्थितिः ज्ञानिनः न युज्यते। अतः
सर्वान् मनोदोषान् त्यजेत्। देववत् पूज्यत्वं भवतु, पूज्यत्वं प्राप्नोतु, ज्ञानी भूत्वा पूज्यत्वं प्राप्नोतु। वराहवत् आचरः आचरणं मास्तु इति। अतः एव शास्त्रेषु उक्तः अस्ति, कामादित्याग हेतवः, कामना विषयेषु दोषदृष्टिः, कामादीनां दोषदृष्टिः। दोषदृष्टिः यदि दृष्टिः भवति तर्हि तर्हि त्यागमपि कर्तुं शक्यम्। अतः कामादीनां परित्यागे निमित्तभूतानि शास्त्राणि सन्ति। अतः मोक्षशास्त्रेषु, मोक्षप्रतिपादिके शास्त्रेषु वर्तन्ते कथं कामादीनां त्यागः कर्तव्यः इति। तान् अन्विष्य त्यक्त्वा कामादीन्, सर्वान् कामादीन् त्यक्त्वा सुखी भव। तेषाम् अभावे पुरुषः सुखी न, ज्ञानी सुखी न भवति। अतः कामादिदोषाः त्यक्तव्याः। कामादीनाम् अभावे एव सुखं भवति, सुखी भवति पुरुषः। अतः तान् अन्विष्य मोक्षशास्त्रेषु प्रतिपादकेषु ग्रन्थेषु प्रसिद्धाः के प्रसिद्धाः कामादित्यागः, कामादीनां परित्यागे निमित्तभूताः हेतवः प्रसिद्धाः काम्यादि दोषदृष्ट्याद्याः। कामना विषयेषु दोषदृष्टि इत्यादयः दृष्टिः। काम्य विषयेषु सौन्दर्य विषयेषु दोषदृष्टिः। तत्तु आध्यात्मिक विषय प्रतिपादकेषु ग्रन्थेषु विस्तृतया तत्र प्रतिपादिताः सन्ति। अतः तान् अन्विष्य अनुसृत्य कामादीन् दोषान् त्यक्त्वा सुखी भवतु, पुरुषः सुखी भवतु इति उक्त्वा त्यजतां कामादिः मनोराज्ये काक्षितिः इति अत्रापि एका शङ्का क्रियते। मनसि विषयाणां चिन्तनमात्रत्वेन कः दोषः? तत्तु दोषाय न भवति इति पृच्छेत्। मनोराज्यम् अनर्थहेतुः भवति। गीतायामपि उक्तम् अस्ति, ध्यायतो विषयान् पुंसः। प्रथमं पुरुषः विषयान् ध्यायति, अनन्तरं विषयेषु सङ्गः भवति। सङ्गात् कामः उत्पद्यते, कामात् क्रोधः इति परम्परया दोषः वर्तते। अतः गीतायाम् उक्तम् अस्ति, मनोराज्यम् अनर्थहेतुः इति। मनोराज्यस्य अनर्थहेतुत्वम् उक्तमस्ति गीतायाम्। अतः अवश्यं त्यक्तव्यम् इति। तत्तु शक्यमेव, जेतुं शक्यं। मनोराज्यं तु जेतुं शक्यमेव, न तु अशक्यम् इति, शक्यमेव। कः उपायः? निर्विकल्पसमाधितः। समाधि अभ्यासं कुरु। निर्विकल्प अभ्यासः तु अन्ते वर्तते, न तु प्रथमे। कथं सम्पाद्यते? तत्तु कथं सुसम्पादः भवति? क्रमात्। तदर्थमेव सविकल्पसमाधिः। सविकल्पसमाधेः पूर्वं किमस्ति? श्रवणं, मननं, निधिध्यासनं। तदर्थं सविकल्पसमाधिः, अनन्तरं निर्विकल्पसमाधिः। सविकल्पसमाधिः इत्युक्ते सम्प्रज्ञातसमाधिः। तेन तत्र तस्यां समाधिवस्थायां तत्र ध्यानं ध्येय इति भेदाः सन्ति। किन्तु निर्विकल्प समाधिवस्थायां भेदः एव अस्ति, तत्र भेदः नास्ति।
अतः सविकल्प समाधिना निर्विकल्प समाधि निर्विकल्प समाधि की सिद्ध्यति तेन ब्रह्मज्ञानं तेन मनोराज्यं जेतुं शक्यम् मनोराज्यं जेतुं शक्यं निर्विकल्प समाधिः सहसा न सिद्ध्यति तत्तु सविकल्प समाधिना सम्पादनीयः अतः क्रमात् इति उच्यते श्रवणं मननं निदिध्यासनं निष्ठार्थं समाधिः तत्तु सविकल्प समाधिः अनन्तरं तत्तु सविकल्प समाधिः अनन्तरं निर्विकल्प समाधिः निर्विकल्प समाधिना मनोराज्यं जेतुं शक्यम् इति अतः तदर्थं तदर्थम् एका एकान्तवासी भवेत् तत्र एकान्त देशे स्थित्वा दीर्घं प्रणवम् उच्चार्य मनोराज्यं विजीयते मनोराज्यस्य जयः कथं भवति विविक्तदेशसेवित्वम् अर्थे जनसंसदि गीतायामपि उक्तम् एकान्तवासी भवेत् एकान्तवासः कर्तव्यः तत्र एकान्ते स्थित्वा योगाभ्यासं कृत्वा पुरुषैः मनोराज्यस्य जयः प्राप्तव्यः जिते सति यदि मनोराज्यस्य जयः भवति तर्हि किं भवति मनः मूकवत् तिष्ठति इति वसिष्ठेन रामाय योगवासिष्ठे बहुधा उक्तम् अस्ति योगवासिष्ठे वसिष्ठेन रामं प्रति उपदेशरूपेण उक्तम् अस्ति मनोराज्ये जिते सति मनः कथं भवति मूकवत् मूकवत् तिष्ठति तत्रापि दृश्यं नास्ति दृश्यम् इति युक्ते आत्मा दृक्स्वरूपः यत् दृश्यं भवति तदपि आत्मव्यतिरेकेण नास्ति यत् दृश्यं तदपि ब्रह्म एव दृश्य आत्मा एव इदं सर्वं दृक्स्वरूपः आत्मा एव सत्यः इदं जगत् ब्रह्म एव आत्मा ब्रह्म एव अतः ब्रह्मात्मनः भिन्नं किमपि नास्ति अतः यत् दृश्यं तत् आत्मव्यतिरेकेण नास्ति नेह नास्ति किंचन इति कठोपनिषदि अपि उक्तमस्ति अतः यत् दृश्यं सत्यम् इति यदा बुद्धिः भवति तर्हि मनसः तस्य मार्जनं मनसः चित्तस्य दृश्यानां निवारणं मार्जनं भवति सा अवस्था निर्वाणवृत्तिः सा अवस्था उत्पन्ना भवति निर्वाणवृत्तिः यदा निश्चयः प्राप्यते एतत् सर्वं ब्रह्म इति आनंद स्वरूप आत्मा ब्रह्म एव इति तदा निर्वाणवृत्तिः इत्युक्ते निर्वाणस्थितिः मोक्ष अवस्था मोक्षस्थितिः उत्पन्ना भवति तदेव सा एव मुक्तिः इति कैवल्यम् इति अतः शास्त्रं सम्यक् विचार्य शास्त्रविषयं सम्यक् गृहीत्वा सर्वान् वासनान् त्यक्त्वा मौनात् मनसः तूष्णीभावात् तद्विना उत्तमपदं न लभ्यते अतः संत्यक्तवासनात् मौनादृते उत्तमं पदं न लभ्यते अतः यदा तत्त्वनिश्चयः जायते ततः न किंचित् अन्यत् कर्तव्यतया विद्यते गुरु उपदेशः श्रुत्वा तदेव श्रवणं
श्रवणम् अनन्तरं मननं निदिध्यासनम् इति श्रवणेन मननेन निदिध्यासनेन इति कृत्वा अनन्तरं निष्ठया आत्मनि सम्यक् निष्ठां प्राप्य सर्वे सर्वान् कामादीन् दोषान् त्यक्त्वा यदा मनः तूष्णीं तिष्ठति मुमुक्षोः वृत्तिरहितया यदा मनः तिष्ठति सा अवस्था एव तत्त्वज्ञान उत्पत्तौ कारणं भवति। अतः एव सा स्थितिः उत्तमा स्थितिः। संत्यक्तवासनात् मौनादृते उत्तमं पदं स्थितिः नास्ति इति योगवासिष्ठे उक्तमस्ति। योगवासिष्ठग्रन्थे तत्र निरूपितम् अस्ति, निश्चितरूपेण उक्तम् अस्ति वसिष्ठेन। अतः यदि यदि दीहि विक्षेप्यते तर्हि किं भवति? भोगदायी कर्म कर्म भोगदायी भवति। अतः यदा दीहि विक्षिप्यते तत्र किं करणीया? अभ्यासपाठवात् तथा समाहिता कर्तव्या समाधिः। अतः सा अवस्था मनसः तूष्णीम् अवस्था, अतः सर्वदा रक्षणीया। यदा दीहि विक्षिप्यते प्रारब्ध कर्मणा भोगदायिना प्रारब्ध कर्मणा पुनः किं कर्तव्या? पुनः सा समाहिता। पुनः सा समाहिता समाहिता इत्युक्ते एकाग्रतया स्थापिता स्यात्। कथम्? असकृत् अभ्यासपाठवात् पुनः पुनः अभ्यासं कृत्वा एकाग्रतया स्थापिता भवतु स्यात्। नो चेत् किं भवति? मनसि अन्ये वृत्तयः उत्पन्नाः भवन्ति, तेन बुद्धिः विक्षेपः भवति। विक्षेपः आत्मज्ञानात् बहिः गच्छति। अतः कदाचित् दिग् विक्षिप्यते, किं कर्तव्या? का कर्तव्या? समाहिता कर्तव्या बुद्धेः मनसः। विक्षेपः यदा यस्य नास्ति, अन्ते उक्तम् अस्ति विक्षेपः यस्य नास्ति, विक्षेपः इत्युक्ते एकाग्रतायाः भङ्गः विक्षेपः। यदा नास्ति न विद्यते ज्ञानिनः, तदा एव उच्यते ब्रह्मवित्वम्। किन्तु आचार्येण तो उक्तम् अस्ति ब्रह्मवित्वं न इति अङ्गीक्रियते, किन्तु किं यस्य विक्षेपः नास्ति तस्य ब्रह्मवित्वं न मन्यते, किन्तु सः ब्रह्म एव इति, न तु ब्रह्म जानाति इति। ब्रह्म इति अन्य वस्तु नास्ति, स्वयं ब्रह्म एव। अतः न तु ब्रह्मवित् स्वयं ब्रह्म एव। अतः ब्रह्मवित्वं न मन्यते, अहमात्मा ब्रह्म एव इति पारदर्शिनः मुनयः वदन्ति। अतः दर्शनादर्शने हित्वा ब्रह्म जानामि इति दर्शनं, ब्रह्म न जानामि इति अदर्शनम्। अतः सर्वान् हित्वा त्यक्त्वा केवलं यः ब्रह्मणि तिष्ठति, ब्रह्म अवस्था अहं ब्रह्म इति ज्ञाने तिष्ठति, सः एव ब्रह्म इति, न तु ब्रह्मवित् इति उच्यते। ब्रह्मवित् ब्रह्मज्ञानी इति कथनं न उचितं भवति इति योगवासिष्ठे उक्तः अस्ति। तदपि आचार्येण अत्र उपपादिताः सन्ति। अतः जीवन्मुक्ति अवस्था एव पराकाष्ठा परमा अवस्था। तत्र
विवर्जनात् जीवस्य मनोमय प्रपंचस्य जीवद्वैतस्य त्यागात् या स्थितिः लभ्यते सा स्थितिः पराकाष्ठा स्थितिः सः कुत्र सिद्ध्यति अत्र एव अस्मिन् जगति एव अतः अत्र अत्र इति अत्र अस्मिन् प्रकरणे अस्मिन् प्रकरणे जीवद्वैतम् ईश्वरनिर्मितद्वैतात् विविच्य सम्यक् विविच्य विवेचितम् अस्ति अत्र अस्मिन् प्रकरणे जीवशिष्टद्वैतमेव बन्धकारणं जीवशिष्टद्वैतं किम् इति सम्यक् विवेच्य ईश्वरशिष्टद्वैतात् जीवसृष्टद्वैतं किम् इति सम्यक् ज्ञात्वा ईश्वरसृष्टद्वैतात् भिन्नम् अस्ति जीवसृष्टद्वैतम् अतः जीवद्वैत ज्ञात्वा जीवद्वैतस्य विवर्जनात् परित्यागात् एव जीवन्मुक्तिः सिद्ध्यति जीवन्मुक्तिः इति अवस्था सा अवस्था पराकाष्ठावस्था परमास्थितिः सा तां स्थितिं प्राप्य पुरुषः कृतकृत्यः भवति ईश्वरसृष्टद्वैत अपेक्षया भेदेन अस्मिन् प्रकरणे जीवसृष्टद्वैतं प्रदर्शितम् अस्ति तद् ज्ञात्वा सम्यक् विविच्य ज्ञात्वा तेन पराकाष्ठा स्थितिः जीवन्मुक्तिस्थितिः लभ्यते पुरुषेण इति द्वैतविवेकप्रकरणस्य समाप्तः कृतः इति श्रीमत्परमहंसपरिव्राजकाचार्य श्री भारती तीर्थ विद्यारण्य मुनिवर्य कृत द्वैतविवेकः समाप्तः। यद्यपि अस्य प्रकरणस्य नाम द्वैत विवेक प्रकरणं द्वैतस्य विवेकेन न तु द्वैतज्ञानं भवति अद्वैत ब्रह्मज्ञानम् एव सिद्ध्यति। द्वैत विवेकः द्वैतस्य विवेचनं सम्यक् विवेचनं कृत्वा किं द्वैतं बन्धकारणं भवति इति सम्यक् आलोच्य जीवशिष्टमेव द्वैत कारणमिति ज्ञात्वा पृथक् ज्ञात्वा ईश्वरशिष्टद्वैतात् ईश्वरशिष्टद्वैतस्य त्यागः कर्तुं न शक्यते जीवशिष्टद्वैतमेव बन्धकारणत्वात् तस्य एव त्यागं कर्तुं शक्यते। तत्रापि शास्त्रीयम् अशास्त्रीयम् इति विविधं द्वैतं सिद्धि तत्तु सम्यक् ज्ञात्वा त्यक्त्वा जीवन्मुक्ति अवस्थां प्राप्नोतु इति अस्य प्रकरणस्य उपदेशः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः। धन्यवाद गुरुजी। धन्यवाद शब्जी। धन्यवादः। धन्यवाद शरण जी। धन्यवादः।